अष्टलक्ष्मी अष्टोत्तरशतनामावलिः ॐ श्रीमातृनमः ॐ श्रीमहारायै नमः ॐ श्रीमत्सिंहासनेश्वर्यै नमः ॐ श्रीमन्नारायणप्रीतायै नमः ॐ स्निग्धायै नमः ॐ श्रीमत्यै नमः ॐ श्रीपतिप्रियायै नमः ॐ क्षीरसागरसम्भूताय नमः ॐ नारायणदयालयाय नमः ैरावनादिसम्पूज्यायै नमः ॐ दिग्गजावांसहोदर्यै नमः ॐ उच्चैश्रवः सहोद्भूतायै नमः ॐ हस्तिनादप्रबोधिं नमः ॐ साम्राजदायिन्यै नमः ॐ देव्यै नमः ॐ गजलक्ष्मीस्वरूपिण्यै नमः ॐ सुवर्णादिप्रधात्ये नमः ॐ सुवर्णादिस्वरूपिण्यै नमः लक्ष्मी नमः ॐ महोदाराय नमः ॐ प्रभूतैश्वर्यधायि नमः ॐ नवधान्यस्वरूपाय नमः ॐ लतापादपरूपिणी नमः ॐ मूलिकादिमहारूपायै नमः ॐ धान्यलक्ष्मीमहाविधायै नमः ॐ पशुसम्पत्स्वरूपायै नमः ॐ धनधान्यविवर्तिन्यै नमः ॐ मात्सर्यराशिन्यै नमः ॐ धवीतिविनाशिन् नमः ॐ वेदबुद्धिहराय नमः ॐ सौम्यायै नमः ॐ नमः ॐ विनयादिप्रधाय विनयादि नमः ॐ धीरायै नमः ॐ विनीतार्चान्तोषिण्यै नमः ॐ धैर्यप्रदायै नमः ॐ धैर्यलक्ष्म्यै नमः ॐ धीरत्वगुणवर्तिन्यै नमः ॐ पुत्रपौत्रप्रदायै नमः ॐ स्निग्धायै नमः ॐ नृत्यादिकविवर्तिन्यै नमः ॐ दाम्पत्यधायिन्यै नमः ॐ पूर्णायै नमः ॐ पतिपत्नीसुताकृत्यै नमः ॐ बहुबान्धवत्यायिन्यै नमः सन्तानलक्ष्मीरूपायै नमः ॐ मनोविकासदात्यै नमः ॐ बुद्धेरैकाग्रदायिन्यै नमः ॐ विद्याकौशलसन्दाप्त्र्यै नमः ॐ नानाविज्ञानवर्तिन्यै नमः ॐ बुद्धिशुद्धिप्रधात्र्यै नमः ॐ महादेव्यै नमः ॐ सर्वसम्पूजता नमः ॐ विद्यामङ्गलधायिन्यै नमः ॐ भोगविद्याप्रदात्र्यै नमः ॐ योगविद्याप्रदायिन्यै नमः हिरन्तःसमाराज्यै नमः ॐ ज्ञानविद्यासुधायिन्यै नमः ॐ विद्यालक्ष्म्यै नमः ॐ विद्यागौरवधायिन्यै विद्या नमः ॐ विद्यानामाकृत्यै शुभायै नमः ॐ सौभाग्यभाग्यदायै नमः ॐ भाग्यभोगविधायिन्यै नमः ॐ प्रसन्नायै नमः ॐ परमायै नमः ॐ आराध्यायै नमः ॐ सौशील्यगुणवर्धिन्यै नमः ॐ वरसन्तानप्रधाय नमः ॐ पुण्याय नमः ॐ सन्तानवरदायिन्यै नमः ॐ जयत्कुटुम्बिन्यै नमः ॐ आदिलक्ष्म्यै नमः ॐ वरसौभाग्यदायिन्यै नमः ॐ वरलक्ष्म्यै नमः ॐ भक्तरक्षणतत्पराय नमः ॐ सर्वशक्तिस्वरूपायै नमः ॐ सर्वशक्तिस्वरूपायै नमः ॐ सर्वसिद्धिप्रदायिन्यै नमः ॐ सर्वेश्वर्यै नमः ॐ सर्वपूज्यायै नमः ॐ सर्वलोकप्रपूजितायै नमः ॐ दाक्षायिण्यपरवशाय नमः ॐ लक्ष्म्यै नमः ॐ कृपापूर्णायै नमः ॐ दयानिधये नमः ॐ सर्वलोकसमाख्याय नमः ॐ सर्वलोकेश्वरेश्वर्यै नमः ॐ सर्वोन्नत्यप्रदायै नमः ॐ श्रिये नमः ॐ सर्वत्र विजयङ्कर्यै नमः ॐ सर्वश्रियै नमः ॐ विजयलक्ष्म्यै नमः ॐ शुभावहायै नमः ॐ सर्वलक्ष्म्यै नमः ॐ अष्टलक्ष्मीस्वरूपायै नमः ॐ सर्वदिक्पालपूजितायै नमः ॐ धारिद्रदुःखहन्त्र्यै नमः ॐ सम्पदां समृद्ध्यै नमः ॐ समाहारायै नमः ॐ भक्तानुग्रहकारिण्यै नमः ॐ पद्मालयायै नमः ॐ पादपद्मायै नमः ॐ करपद्मायै नमः ॐ मुखाम्बुजायै नमः ॐ पद्मेक्षणाय नमः ॐ पद्मगन्धायै नमः ॐ पद्मनाभुदीश्वर्यै नमः ॐ पद्मासनस्य जनन्यै नमः ॐ बुदम्बुजुविकासन्यै नमः इति अष्टलक्ष्मी अष्टोत्तरशतनामा